नमः श्वेतवराहाय महाकोलाय भूपते यज्ञान्गाय शुभान्गाय सर्वज्ञाय परात्मने ॐ श्वेतंबराह वपुषं क्षितिमुद्धरन्तम् शङ्गारि सर्ववरदाभययुक्तबाहुम् ध्यायेन्निजैश्च तनुभिः सकलैरुपेतम् पूर्णं विभुं सकलवाञ्छितसिद्धयेजम् हस्तौ हंसपतिः पातु पातु सर्वाङ्गुलीर्हरिः सर्वाङ्गश्चिबुकं पातु पात्वष्टौ कालनेमिः मुखं तु मधुहा पातु दन्तान् दामोदरोऽवतु नासिकाम् अव्ययः पातु नेत्रे सूर्येन्दुलोचनः फालं कर्मफलाध्यक्ष पातु कर्णौ महारथः शेषशायी शिरः पातु केशान् पातु निरामयः।